स्वस्ति श्री गणनायकं गजमुखं मुरेश्वरं सिद्धिदं वल्लाळो मुरुडं विनायकमहं चिन्तामणि स्थेवरं लीणाद्रिम् गिरिजात्मकं सुरवरदं विघ्नेश्वरं ओसरं ग्रामे राञ्झणसंस्थितं गणपति कुर्यात् सदा मङ्गलम् शुभमङ्गलसावधा गङ्गासिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी शरयो महेन्द्रतनया शर्मन्वती वेदिका क्षेत्रा वेत्रवती महासुरनदी गया गंडकी पूर्णा पूर्णजलै समुद्रसहिता कुर्यात् सदा मङ्गलं शुभमङ्गल सावधा लक्ष्मीः कौस्तुभ पारिजातक सुरा धन्वतरीश्चन्द्रमा गावः कामदुधा सुरेश्वर गजोरम्भादिदेवाङ्गना दे अश्वः सप्तसुखो दिशं हरिधनुः शङ्खोऽमृतं चाम्बुधे रत्नानिह चतुर्दश प्रतिदिनं कुर्यात् सदा मङ्गलम् शुभमङ्गल सावधा राजा भीमक रुक्मिणी सनयनी देखो निचिन्ता करे हि कन्या सगुणावरा नृपवरा कवणा सीम्या देजे कृष्ण नवरा, कृष्णनवरासे समर्पो भणे त्यासे, त्यासे पुसणे, कुर्यात् सदा मङ्गलम् शुभमङ्गल सावधा लक्ष्मी कौस्तुभपाचजन्यधनुः हे अन्धिकारि श्रीहरि ब्रह्माकुजरपारिजातका सुधा देवेन्द्र हि आवरी दैत्यां प्राप्तसुरा विधुविषुहरः हरा उच्चैश्रवा भास्करा धेनु वैद्यवरा वधुसी सवदा कुर्यात् सदा मङ्गलम् शुभमङ्गलसावधा औदार्येतरान्ति जगति जो जाहला आश्रया दावी देवनी धैर्य अज्ञमनुषा सन्मार्गतो अक्षया जो राजा जलकादिका जलहिते दे निश्चला गार्हस्थ्याश्रमतो तु वधूवरा देवो सदा मङ्गलम् शुभमङ्गलसावधा आलीलग्नघटी समीपनवरा समेपनवरा वाघरा गृह्योत्ये मधुपल्क पूजनकरा अन्तः पटाते धरा दृष्टा दृष्टवधुवरा न करता दोघे कराभियुभि बाजन्त्रे बहु गलबला न करणे प्रेमे सदा पाहत शुभमङ्गल सावधा